पूजितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं स्वाहा सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकम् ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं स्वाहा विवृत्तास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिविरूपाश्रितं स्वाहा चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं श्रिया सुशोभितो रस्कं रत्नकेयूरमुद्रितं स्वाहा तप्तकाञ्चनसङ्काशं पीतनिर्मलवाससम् इन्द्रादिसुरमौलिष्टस्फुरन्माणिक्यदीप्तिभिः स्वाहा पदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानं मुदान्वितं स्वाहा स्वहृत्कमलसंवासं कृत्वा लुकवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षार्थसम्भवः स्वाहा सर्वगोपिस्तम्भवासः फालं मे रक्षतु ध्वनिम् नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्वाहा स्मृतिं मे पातु नृहरिः मुनिवर्यस्तुतिप्रियः नासं मे सिंहनासस्तु मुखं लक्ष्मीमुखप्रियः स्वाहा सर्वविद्याधिपः पातु नृसिंहो रसना मम वक्त्रं पात्विन्दुवदनं सदा प्रह्लादवन्दितः स्वाहा नृसिंहः पातु मे कण्ठं स्कन्धौ भूधरार्थकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ स्वाहा नृसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः स्वाहा मध्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिं मे पातु बृहरिः स्वनाभिब्रह्मसंस्तुतः स्वाहा कोटयः कट्यां यस्यासौ पातु मे कटिम् गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपः स्वाहा मनोभवः पातु जानुमीनररूपधृक् जङ्घे पातु धराभारहर्तायोऽसौ नृकेसरी स्वाहा पादौ मे बृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनु स्वाहा महोग्रः पूर्वतः पातु महावीराग्रजोभितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ स्वाहा पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां सौम्यां भीषणविग्रहः स्वाहा ईशान्यां पातु भद्रो मे
मोक्षप्रदायकः संसारभयतः पातु मृत्योर्मृत्युर्मृकेसरी स्वाहा। गर्जन्तम् गर्जयन्तम् निजभुजपटलम् स्फोटयन्तम् हरन्तम् गर्जन्तम् गर्जयन्तम् निजभुजपटलम् स्फोटयन्तम् हरन्तम् स्वाहा। दिव्यन्तम् तापयन्तम् दिविभुवि दिविजम् क्षेपयन्तम् क्षिपन्तम् दिव्यन्तम् तापयन्तम् दिविभुवि दिविजम् क्षेपयन्तम् क्षिपन्तम् स्वाहा। क्रन्दन्तम् रोषयन्तम् दिशि दिशि सततम् संहरन्तम् हरन्तम् क्रन्दन्तम् रोषयन्तम् दिशि दिशि सततम् संहरन्तम् हरन्तम् स्वाहा। वीक्षन्तम् घूर्णयन्तम् कलनिकरशतैर्दिव्यसिंहम् नमामि वीक्षन्तम् घूर्णयन्तम् कलनिकरशतैर्दिव्यसिंहम् नमामि स्वाहा। श्रीनरसिंह जय नरसिंह जय जय नरसिंह स्वाहा। श्रीनरसिंह जय नरसिंह जय जय नरसिंह स्वाहा। श्रीनरसिंह जय नरसिंह जय जय नरसिंह स्वाहा। श्रीनरसिंह जय नरसिंह जय जय